జై శ్రీరామ్ అండి ఇప్పుడు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ సంయమయోగంలోని నలభై రెండవ శ్లోకాన్ని నేర్చుకుందాం ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండు సార్లు చెప్తానండి మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి అథవా యోగినామేవ వా कुले कुले भवति भवति धीमताम धीमताम एतद्धि एतद्धि दुर्लभतरम दुर्लभतरम लोके लोके जन्म जन्म यदी दृश्यम यदीदृशम् इडु मलि अथवा अथवा योगिनामेव योगिनामेव कुले कुले भवति भवति धीमतां धीमताम् धीमताम, एतद्धि ఏతద్ధి దుర్లభతరం దుర్లభతరం లోకే లోకే జన్మ జన్మ యదీదృశ్యం దృశ్యం ఇప్పుడు ఈ శ్లోకాన్ని ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి अथवा योगिनामेव अथवा योगिनामेव कुले भवति धीमतां कुले भवति धीमताम् एतद्धि दुर्लभतरम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् लोके जन्मयदीदृशम् इडु मलि अथ वा योगिनामेव अथवा योगिनामेव कुले भवति धीमतां कुले भवति धीमताम् एतद्धि दुर्लभतरम् దుర్లభతరం లోకే జన్మయీశం లోకే జన్మయీదృశం ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒక్కసార్లు చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి అథవా యోగి నామే కులే ధీమతాం एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्मयदीदृश्यम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथ योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथ वा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथ वा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् ि दुर्लभतरं लोके जन्म यदीदृशम् अथ योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथ योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् अथ वा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरम् लोके जन्म यदीदृश्यम् अथ योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथवा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथ वा योगिनामेव कुले भवति धीमतां एतद्धि दुर्लभतरं लोके जन्म यदीदृश्यम् अथ वा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि लोके जन्म यदीदृश्यम् मनो भगवद्गीता आरव अध्यायम् ఆత్మ యోగంలోని నలభై రెండవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి నలభై మూడవ శ్లోకంతో మళ్ళీ కలుద్దాం జై శ్రీరామ్ రామ రామ రా